विष्णवे परमात्मने नमः श्री विष्णवे परम विश्वर्वषटकारो भूत भव्यभवत्भु भूतकृद्भूत भवो भूतात्मा भूतभावन भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययपुरुषसाक्षी क्षेत्रेऽज्ञोऽक्षरमेव च योगो योगविधान्नेता प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवपुरुषोत्तमः सर्वा सर्वशिवस्त्राणर्भूताभिर्निरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षौ महास्वनः अनादिनिधनौ धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मर प्रभुः विश्वकर्मा मनुस्त्वस्था स्थविस्तस्थविरौ ध्रुवः अग्राह्य शाश्वतो कृष्णो लोहिता च प्रदर्दनः प्रभूतश्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणधः प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनवी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्श कृतज्ञः कृतिरा वसुरो वसुम नासत्य समात्मा संवितः समः अमोघा पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो भौशिराभुर्विश्वयोनिशुचिश्रवाः अमृतश्वासितस्थाणुर्भराद्रोहो महाकृताः सर्वगा सर्वविद्वानर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंशः चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः हनगोविदयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघा शुचिरूजितः अरिन्द्रसङ्गः सर्गो धृवात्मा नियमो यमः वेद्यो वैद्यः सभायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिलदेशवपुः श्रीमान् मे ज्ञात्मा महादृव्यक् महिश्वासो महीभर्ता श्रीनिवास सदाङ्गतिः समन्वितात्मा सुभाक्षान्ति श्रीधरः न क्रोधो न च मात्सर्यम् न लोभो न स्वामतिः भवन्तीकृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे दोषचन्द्राङ्क नक्षत्राखम् दिशो दुर्महोदतिः वासुदेवस्य वीर्येण उदृतानि महात्मनः सहस्रासुरिमर्दरकम् स्वयक्षूरगराक्षसम् जगद्वशीमपदेतम् कृष्णस्य सहचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वम् वेदोरवन्दति वासुदेवात्मकान्याहम् क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमान् योगो ज्ञानम् साङ्ख्यम् विद्या शिल्पादिनव च वेदाः शास्त्राणि विज्ञानम् एतत् सर्वम् जनार्दनात् एको विष्णुर्महद्भूतम् पृथग्भूतानेकदः त्रिलोकाभ्यात्मभूतात्मा भुङ्क्ते विश्वभुक्तयः इमं स्तुमं भगवतो विष्णुर्व्यासेन कीर्ति